नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य षड्विंशतिकथायाः विषये आलोचनां करिष्यामः। एतस्याः षड्विंशतिकथायाः शीर्षकस्य नाम भवति धन्यः त्वमसि धर्मराजः। तर्हि आगच्छन्तु विषयारम्भं कुर्मः। पाण्डवाः श्रान्ताः सन्तः अरण्यस्थस्य एकस्य वृक्षस्य अधः व्यश्राम्यन् युधिष्ठिरः अवदत्, भोः नकुल, अन्वेषय निकटे कुत्रापि जलमस्ति न वा। सर्वे पिपासवाः सन्ति। नकुलः वृक्षस्योपरि आरुह्य एकस्य सरोवरस्यान्वेषणम् अकरोत्। तदनु एकं पात्रं धृत्वा तत्सरोवरं प्रति जलमानेतुम् अगच्छत्। नकुलः अचिन्तयत्, आदौ जलं पास्यामि, तदनन्तरं पात्रे जलं पूरयित्वा नेष्यामि। यदा नकुलः अंजलिं कृत्वा जलं पातुम् उद्यमत्, तदा हठादेव एकः यक्षः आविर्भूय उवाच, भोः पथिक, आदौ मम प्रश्नस्योत्तरं देहि, तदनु जलं पास्यसि। यक्षस्य वचनमवहेलनं कृत्वा नकुलः जलम् अपीबत्। जलपानात् परं नकुलः तत्रैव मूर्छितः सन् अपतत्। कतिपयघण्टाः व्यतीताः जाताः। तदनु युधिष्ठिरः व्यचिन्तयत्, एतावता नकुलः किमर्थं नैव प्रत्यावर्तते। ततः परं युधिष्ठिरः सहदेवं प्रचोदयामास। सहदेवोऽपि जलं पातुं व्यग्रोऽभूत्। अतः यक्षस्य वचनम् अश्रुत्वा जलं पीत्वा मूर्छितोऽभूत्। तौ द्वौ प्रश्नस्य उत्तरं दातुम् असमर्थौ आस्ताम् इति हेतोः मूर्छिता बभताम्। दीर्घसमयः व्यतीतः, कोऽपि प्रत्यावर्तनं नाकरोत्। इति कारणात् युधिष्ठिरः दुःखितः सन् स्वयं अन्तिमे एकाकी पुष्करिणीं प्रति आयातवान्। तत्र सः अपश्यत् चत्वारः
भ्रातराः मूर्छितावस्थायां पतितवन्ताः आसन् इति दृष्ट्वा युधिष्ठिरः व्याकुलोऽभूत्। चिन्तायां सत्यां जलं पातुं प्रस्तुतोऽभवत्। तदा यक्ष्याः तत्र आविर्भूय युधिष्ठिरमकथयत्, भोः धर्मराज, आदौ मम प्रश्नस्योत्तरं त्वं देहि, तदनु जलं त्वं पास्यसि, नो चेत् तवावस्था अपि तथैव भवति यथा चतुर्णां भ्रातॄणाम् अभवत्। यक्षस्य वचनं श्रुत्वा तस्याभिवादनं च कृतवान् धर्मराजः। तदनु यक्ष्यम् अवदत्, भोः यक्ष्य, भवान् प्रश्नं पृच्छतु, यथा बुद्धि उत्तरम् अहं प्रदास्यामि इति। यक्षेण नैके प्रश्नाः पृष्टाः आसन्। सर्वेषां प्रश्नानाम् उत्तरं धर्मराजः अपि अददात्। यक्षराजः धर्मराजात् उत्तरं श्रुत्वा तस्मिन् धर्मराजे प्रसन्नः सन् आनन्दम् अन्वभूत्। यक्ष्यः आनन्दितः सन् अवोचत्, त्वमिदानीं जलं पातुं शक्नोषि। तव जलपानात् परम् एतेषु चतुर्षु भ्रातृषु कोऽपि चेतनतां प्राप्स्यति इति युधिष्ठिरः उवाच। यदि इत्थं भविष्यति तर्हि नकुलं सचेतयतु इति। यक्ष्यः आश्चर्यः सन् उवाच, भोः युधिष्ठिर, त्वम् आत्मीयो भ्रातरौ भीमार्जुनौ त्यक्त्वा किमर्थं विमातारं भ्रातरं सचेतयितुम् इच्छसि? किमस्य कारणम्? एतच्छ्रुत्वा युधिष्ठिरः अवदत्, यथा कुन्ती चैव माद्री च द्वे भार्ये च पितुर्मम, मातृभ्यां सममिच्छामि, तस्मान्नकुलो जीवतु। एतस्य श्लोकस्य अयं भवति आशयः। मम पितुः द्वे पत्न्यौ स्तः। एते द्वे मातरौ मत्कृते समाने भवतः। भीमार्जुनाभ्यां कोऽपि यदि जीविष्यति चेत् कुन्ती पुत्रवती भविष्यति।
द्वाभ्यां विना अहम माद्रीं कुंती सदृशीं पुत्रवतीं द्रष्टुमिच्छामि। अतः भोः यक्ष्य आत्मानं हन्मि इति चिन्तयामि। तदनु प्रमोदितः सन् यक्ष्यः उवाच त्वमसि धन्यः भोः धर्मराजः। शिक्षा परहिताय यतनीयम्। अद्य एतावत् पर्यन्तं षड्विंशतिकथायाः विषये वयम् आलोचनां कृतवन्तः। श्वः सप्तविंशतिकथायाः विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।